ध्यायेत् शुकलकपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिसरोजे शिशिकलधरां वल्लकीं वादयन्तीं कल्हाराबद्धमालां नियमितविलसच्चूलिकां रक्तवस्त्रां मातङ्गीं शङ्खपत्रां मधुमदविवशां चित्रकोद्भासिफालाम् आराध्य मातश्चरणाम्बुजे ते ब्रह्मादयो विस्तृतकीर्तमायुः अन्ये परं वा विभवं मुनीन्द्राः परां श्रियं भक्तिपरेण चान्ये नमामि देवीं नवचन्द्रमौलेः मातङ्गिनी चन्द्रकलावतंसाम् आम्नाय प्राप्ति प्रतिपादितार्थं प्रबोधयन्तीं प्रियमादरेण विनम्रदेवस्थिरमौलिरत्नैः विराजितं ते चरणारविन्दम् आकृत्रिमाणं वचसां विशुक्लां पदां पदं शिक्षितनूपुराभ्याम् कृतार्थयन्तीं पदवीं पदाभ्याम् आस्फालयन्तीं कलवल्लकीं तां मातङ्गिनीं सद्धृदयां धिनोमि लीलाशुकां शुद्धनितम्बबिम्बाम् तालीदलेनार्पितकर्णभूषां माध्वीमदोद्घूर्णितनेत्रपद्मां घनस्तनीं शम्भुवधूं नमामि तटिल्लता कान्तिमनर्घ्यभूषाम् चिरेण लक्ष्म्या नवरोमराज्या स्मरामि भक्त्या जगतामधीशे वलित्रयाढ्यं तममध्यमम्बा नीलोत्पलां शुश्रियमावहन्तम् काञ्च्या कटाक्षैः कमलाकराणां कदम्बमालाञ्चितकेशपाशं मातङ्गकन्ये हृदि भावयामि ध्यायेऽहमारक्तकपोलबिम्बम् बिम्बाधरं न्यस्तललामरम्यमालोललीलालकमायताक्षम् मन्दस्मितं ते वदनं महेशी स्तुवेन्महं शङ्करधर्मपत्नी मातङ्गिनीं वागधिदेवतां तां स्तुवन्त्ये भक्तियुता मनुष्याः परां श्रियं नित्यमुपाश्रयन्ती परत्र कैलासतले वसन्ति।